इति ब्रह्मसहित महासरस्वतीं आवाहयामि स्थापयामि पूजयामि नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो लक्ष्मी प्रचोदयात् महाविष्णु समेत महालक्ष्मीं आवाहयामि स्थापयामि पूजयामि महाविष्णु महालक्ष्मीं आवाहयामि स्थापयामि पूजयामि सांगं सायं समासशक्ति भद्रपुत्र परिवार समेतेन इति रुद्रसहित महागौरीं आवाहयामि स्थापयामि पूजयामि त्रयंबकं यजामहे सुगन्धिं पुष्टिवर्धनं सर्वारोग्यं विमोचनात् दुष्टोर्यमामृतात् मृत्युंजयमावाहयामि स्थापयामि पूजयामि ततस्तः नवग्रह मंडपाराधनं करिष्ये प्रथमतः सूर्याष्टे सम्प्राप्य सूर्यपूजां कारयेत् सूर्यध्यानं प्रवक्ष्यामि आत्मवीडवशान्तिरस्तु अधिदेवता प्रत्यदेवता सहित मण्डप मध्ये सूर्यग्रहमावाहयामि स्थापयामि पूजयामि चन्द्राष्टे सम्प्राप्य चन्द्रपूजां कारयेत् चन्द्रध्यानं प्रवक्ष्यामि ज्ञानपीडवशान्तिरस्तु सांगं सायं सवासशक्ति भद्रपुत्र परिवार समेतेन अधिदेवता प्रत्यदेवता सहित सूर्यग्रहिच्च आग्नेयभागे चन्द्रग्रह आवाहयामि स्थापयामि पूजयामि बुधारिष्टे सम्प्राप्य बुधपूजां कारयेत् बुधध्यानं प्रवक्ष्यामि कलत्रपीडोपशान्तिरस्तु अधिदेवता प्रत्यदेवता सहित सूर्यग्रहिच्च दक्षिणभागे अंगारग्रहम् आवाहयामि स्थापयामि पूजयामि बुधारिष्टे सम्प्राप्य बुधपूजां कारयेत् बुधध्यानं प्रवक्ष्यामि यजमानत्याः बुद्धिपीडोपशान्तिरस्तु अधिदेवता प्रत्यदेवता सहित सूर्यग्रहिच्च ईशान्यभागे बुधग्रहमावाहयामि स्थापयामि पूजयामि गुरुवारिष्टे सम्प्राप्य गुरुपूजां कारयेत् गुरुध्यानं प्रवक्ष्यामि यजमानत्याः कलत्रपीडोपशान्तिरस्तु अधिदेवता प्रत्यदेवता सहित बृहस्पति ग्रहमावाहयामि स्थापयामि पूजयामि शुक्रारिष्टे सम्प्राप्य शुक्रपूजां कारयेत् शुक्रध्यानं प्रवक्ष्यामि यजमानत्याः पत्नीपीडोपशान्तिरस्तु अधिदेवता प्रत्यदेवता सहित शुक्रग्रहमावाहयामि स्थापयामि पूजयामि शनियारिष्टे सम्प्राप्य शनिपूजां कारयेत् शनिध्यानं प्रवक्ष्यामि प्राणपीडोपशान्तिरस्तु अधिदेवता प्रत्यदेवता सहित सूर्यग्रहिच्च एवं पश्चिमभागे शनेश्वरग्रहमावाहयामि स्थापयामि पूजयामि राहुवारिष्टे सम्प्राप्य राहुपूजां कारयेत् राहुध्यानं प्रवक्ष्यामि ऋणः पीडोपशान्तिरस्तु अधिदेवता प्रत्यदेवता सहित सूर्यग्रहिच्च नैऋतिभागे राहुग्रहमावाहयामि स्थापयामि पूजयामि केत्वारिष्टे सम्प्राप्य केतुपूजां कारयेत् केतुध्यानं प्रवक्ष्यामि यजमानत्याः रोगपीडोपशान्तिरस्तु अधिदेवता प्रत्यदेवता सहित सूर्यग्रहिच्च वायुभागे केतुगणमावाहयामि स्थापयामि पूजयामि नमस्कारं చేసుకోండి ఒకసారి చెప్పుకోండమ్మా ఆదిత్యాయ సోమాయ మంగళాయ బుధాయ చ గురు శుక్ర శనిభ్యస్య రాహవే కేతవే నమో నమః ఆదిత్యాది నవగ్రహ దేవతాభ్యో నమః అనేక ప్రార్థన పూర్వక నమస్కారాన్ని సమర్పయామి మళ్ళీ వన్నమ్మ ఇంద్రం విశ్వరూపిణ్యే నమః ప్రాగ్భాగే ఇంద్రదిక్పాలకమావాహయామి స్థాపయామి పూజయామి ప్రాగ్భాగే ఇంద్రదిక్పాల